श्री विष्णु प्रोक्तम शिवार्चन महिमा स्तोत्रम। शिव पूजां विना नान्य दुहितं मोक्ष कारणम। धर्मार्थ काम मोक्षाणां साधनं शिव पूजनम। यह शं करोति सर्वेषां स्मृतः संपूजितः प्रभुः। स शंकरः पूजनीयो नियमेनान्वहं मुदा। य शिवो मंगला जानीः विधते मंगलम नृणाम्। स एव शंकरस्तस्मात् स्यैवाभ्यर्चनं वरम्। शंकरं यो अर्चये नित्यं त्रिकालं सर्वसाधनैः। शंकरः शंकरत्वेव प्रीतस्तन्नियमात् प्रभुः। संसारसागरं तर्तुं तरीर्णामैव शंकरम्। नान्यनाम तथा सार घोर संसार तारकम। शांकरम नाम विमला मिष्टार्थ फलदम विधे। तन्नाम मुक्तिदम भव्यम संसार भय नाशकम। शंकर स्मरणम नित्यम तथा शंकर पूजनम। इहामुत्रार्थ लाभाय कर्तव्यम नित्य कर्मवत। तत्यागे तु भवत्येव प्रवेशो निरय निर्णाम। कीर्तादेषु च सर्वेषु युगेषु भवमुक्तये। पूजनीयो महादेवो ब्राह्मणैश्च सुरासुरैः। हरः स्मर हरो ब्रह्मन् घोर संसार तारकः। हृतः स्मरो महेशेन स संसार प्रवर्तकः। परम तव्यभिचारेण भक्ति कार्या महेश्वरी। शिव पूजां विना नान्य दुहितं मोक्ष कारणम। धर्मार्थ काम मोक्षाणां साधनं शिव पूजनम। यह शं करोति सर्वेषां स्मृतः संपूजितः प्रभुः। स शंकरः पूजनीयो नियमेनान्वहं मुदा। य शिवो मंगला जानीः विधते मंगलम नृणाम्। स एव शंकरस्तस्मात् स्यैवाभ्यर्चनं वरम्। शंकरं यो अर्चये नित्यं त्रिकालं सर्वसाधनैः। शंकरः शंकरत्वेव प्रीतस्तन्नियमात् प्रभुः। संसारसागरं तर्तुं तरीर्णामैव शंकरम्। नान्यनाम तथा सार घोर संसार तारकम। शांकरम नाम विमला मिष्टार्थ फलदम विधे। तन्नाम मुक्तिदम भव्यम संसार भय नाशकम। शंकर स्मरणम नित्यम तथा शंकर पूजनम। इहामुत्रार्थ लाभाय कर्तव्यम नित्य कर्मवत। तत्यागे तु भवत्येव प्रवेशो निरय निर्णाम। कीर्तादेषु च सर्वेषु युगेषु भवमुक्तये। पूजनीयो महादेवो ब्राह्मणैश्च सुरासुरैः। हरः स्मर हरो ब्रह्मन् घोर संसार तारकः। हृतः स्मरो महेशेन स संसार प्रवर्तकः। परम तव्यभिचारेण भक्ति कार्या महेश्वरी। शिव पूजां विना नान्य दुहितं मोक्ष कारणम। धर्मार्थ काम मोक्षाणां साधनं शिव पूजनम। यह शं करोति सर्वेषां स्मृतः संपूजितः प्रभुः। स शंकरः पूजनीयो नियमेनान्वहं मुदा। य शिवो मंगला जानीः विधते मंगलम नृणाम्। स एव शंकरस्तस्मात् स्यैवाभ्यर्चनं वरम्। शंकरं यो अर्चये नित्यं त्रिकालं सर्वसाधनैः। शंकरः शंकरत्वेव प्रीतस्तन्नियमात् प्रभुः। संसारसागरं तर्तुं तरीर्णामैव शंकरम्। नान्यनाम तथा सार घोर संसार तारकम्। शांकरं नाम विमला मिष्टार्थ फलदम विधे। तन्नाम मुक्तिदम भव्यम संसार भय नाशकम। शंकर स्मरणम नित्यम तथा शंकर पूजनम। इहामुत्रार्थ लाभाय कर्तव्यम नित्य कर्मवत। तत्यागे तु भवत्येव प्रवेशो निरय निर्णाम।
कीर्तादेषु च सर्वेषु युगेषु भवमुक्तये पूजनीयो महादेवो ब्राह्मणैश्च सुरासुरैः हरः स्मर हरो ब्रह्मन् घोर संसार तारकः हृतः स्मरो महेशेन स संसार प्रवर्तकः परम तव्यभिचारेण भक्तिः कार्या महेश्वरे शिव पूजां विना नान्य दुहितं मोक्ष कारणं धर्मार्थ काम मोक्षाणां साधनं शिव पूजनं यः शं करोति सर्वेषां स्मृतः संपूजितः प्रभुः स शंकरः पूजनीयो नियमेनान्वहं मुदा यः शिवो मंगला जानीः विधते मंगलं नृणां स एव शंकरस्तस्मात् स्यैवाभ्यर्चनं वरम् शंकरं यो अर्चये नित्यं त्रिकालं सर्वसाधनैः शंकरः शंकरत्वेव प्रीतस्तन्नियमात् प्रभुः संसारसागरं तर्तुं तरीर्णामैव शंकरं नान्यनाम तथा सार घोर संसार तारकं शांकरं नाम विमला मिष्टार्थ फलदं विधे तन्नाम मुक्तिदं भव्यं संसार भयनाशकं शंकर स्मरणं नित्यं तथा शंकर पूजनम् इहामुत्रार्थ लाभाय कर्तव्यं नित्य कर्मवत् तत्यागे तु भवत्येव प्रवेशो निरय नृणां कीर्तादेषु च सर्वेषु युगेषु भवमुक्तये पूजनीयो महादेवो ब्राह्मणैश्च सुरासुरैः हरः स्मर हरो ब्रह्मन् घोर संसार तारकः हृतः स्मरो महेशेन स संसार प्रवर्तकः परम तव्यभिचारेण भक्तिः कार्या महेश्वरे शिव पूजां विना नान्य दुहितं मोक्ष कारणं धर्मार्थ काम मोक्षाणां साधनं शिव पूजनं यः शं करोति सर्वेषां स्मृतः संपूजितः प्रभुः स शंकरः पूजनीयो नियमेनान्वहं मुदा यः शिवो मंगला जानीः विधते मंगलं नृणां स एव शंकरस्तस्मात् स्यैवाभ्यर्चनं वरम् शंकरं यो अर्चये नित्यं त्रिकालं सर्वसाधनैः शंकरः शंकरत्वेव प्रीतस्तन्नियमात् प्रभुः संसारसागरं तर्तुं तरीर्णामैव शंकरं नान्यनाम तथा सार घोर संसार तारकं शांकरं नाम विमला मिष्टार्थ फलदं विधे तन्नाम मुक्तिदं भव्यं संसार भयनाशकं शंकर स्मरणं नित्यं तथा शंकर पूजनम् इहामुत्रार्थ लाभाय कर्तव्यं नित्य कर्मवत् तत्यागे तु भवत्येव प्रवेशो निरय नृणां कीर्तादेषु च सर्वेषु युगेषु भवमुक्तये पूजनीयो महादेवो ब्राह्मणैश्च सुरासुरैः हरः स्मर हरो ब्रह्मन् घोर संसार तारकः हृतः स्मरो महेशेन स संसार प्रवर्तकः परम तव्यभिचारेण भक्तिः कार्या महेश्वरे शिव पूजां विना नान्य दुहितं मोक्ष कारणं धर्मार्थ काम मोक्षाणां साधनं शिव पूजनं यः शं करोति सर्वेषां स्मृतः संपूजितः प्रभुः स शंकरः पूजनीयो नियमेनान्वहं मुदा यः शिवो मंगला जानीः विधते मंगलं नृणां स एव शंकरस्तस्मात् स्यैवाभ्यर्चनं वरम् शंकरं यो अर्चये नित्यं त्रिकालं सर्वसाधनैः शंकरः शंकरत्वेव प्रीतस्तन्नियमात् प्रभुः संसारसागरं तर्तुं तरीर्णामैव शंकरं नान्यनाम तथा सार घोर संसार तारकं शांकरं नाम विमला मिष्टार्थ फलदं विधे
तन्नाम मुक्तिदं भव्यं संसारभयनाशकं शङ्करस्मरणं नित्यं तथा शङ्करपूजनम् इहामुत्रार्थलाभाय कर्तव्यं नित्यकर्मवत् तत्त्यागे तु भवत्येव प्रवेशो निरयनिर्णां कीर्तादेषु च सर्वेषु युगेषु भवमुक्तये पूजनीयो महादेवो ब्राह्मणैश्च सुरासुरैः हरः स्मर हरो ब्रह्मन् घोरसंसारतारकः हृतः स्मरो महेशेन स संसारप्रवर्तकः परं तव्यभिचारेण भक्तिः कार्या महेश्वरी शिवपूजां विना नान्य दुहितं मोक्षकारणं धर्मार्थकाममोक्षाणां साधनं शिवपूजनं यः करोति सर्वेषां स्मृतः सम्पूजितः प्रभुः स शङ्करः पूजनीयो नियमेनान्वहं मुदा यः शिवो मङ्गलाजानिः विधते मङ्गलं नृणां स एव शङ्करस्तस्मात् स्यैवाभ्यर्चनं वरं शङ्करं यो अर्चये नित्यं त्रिकालं सर्वसाधनैः शङ्करः शङ्करत्वेव प्रीतस्तन्नियमात् प्रभुः संसारसागरं तर्तुं तरीर्णामैव शङ्करं नान्यनाम तथा सार घोरसंसारतारकं शाङ्करं नाम विमला मिष्टार्थफलदं विधे तन्नाम मुक्तिदं भव्यं संसारभयनाशकं शङ्करस्मरणं नित्यं तथा शङ्करपूजनम् इहामुत्रार्थलाभाय कर्तव्यं नित्यकर्मवत् तत्त्यागे तु भवत्येव प्रवेशो निरयनिर्णां कीर्तादेषु च सर्वेषु युगेषु भवमुक्तये पूजनीयो महादेवो ब्राह्मणैश्च सुरासुरैः हरः स्मर हरो ब्रह्मन् घोरसंसारतारकः हृतः स्मरो महेशेन स संसारप्रवर्तकः परं तव्यभिचारेण भक्तिः कार्या महेश्वरी शिवपूजां विना नान्य दुहितं मोक्षकारणं धर्मार्थकाममोक्षाणां साधनं शिवपूजनं यः करोति सर्वेषां स्मृतः सम्पूजितः प्रभुः स शङ्करः पूजनीयो नियमेनान्वहं मुदा यः शिवो मङ्गलाजानिः विधते मङ्गलं नृणां स एव शङ्करस्तस्मात् स्यैवाभ्यर्चनं वरं शङ्करं यो अर्चये नित्यं त्रिकालं सर्वसाधनैः शङ्करः शङ्करत्वेव प्रीतस्तन्नियमात् प्रभुः संसारसागरं तर्तुं तरीर्णामैव शङ्करं नान्यनाम तथा सार घोरसंसारतारकं शाङ्करं नाम विमला मिष्टार्थफलदं विधे तन्नाम मुक्तिदं भव्यं संसारभयनाशकं शङ्करस्मरणं नित्यं तथा शङ्करपूजनम् इहामुत्रार्थलाभाय कर्तव्यं नित्यकर्मवत् तत्त्यागे तु भवत्येव प्रवेशो निरयनिर्णां कीर्तादेषु च सर्वेषु युगेषु भवमुक्तये पूजनीयो महादेवो ब्राह्मणैश्च सुरासुरैः हरः स्मर हरो ब्रह्मन् घोरसंसारतारकः हृतः स्मरो महेशेन स संसारप्रवर्तकः परं तव्यभिचारेण भक्तिः कार्या महेश्वरी शिवपूजां विना नान्य दुहितं मोक्षकारणं धर्मार्थकाममोक्षाणां साधनं शिवपूजनं यः करोति सर्वेषां स्मृतः सम्पूजितः प्रभुः स शङ्करः पूजनीयो नियमेनान्वहं मुदा यः शिवो मङ्गलाजानिः विधते मङ्गलं नृणां स एव शङ्करस्तस्मात् स्यैवाभ्यर्चनं वरं शङ्करं यो अर्चये नित्यं त्रिकालं सर्वसाधनैः
शङ्करः सकरत्वेव प्रीतस्तन्नियमात् प्रभुः संसारसागरं तर्तुं तरीर्णामैव शङ्करं नान्यनाम तथा सार घोरसंसारतारकं शाङ्करं नाम विमला मिष्टार्थफलदं विधे तन्नाम मुक्तिदं भव्यं संसारभयनाशकम् शङ्करस्मरणं नित्यं तथा शङ्करपूजनम् इहामुत्रार्थलाभाय कर्तव्यं नित्यकर्मवत् तत्त्यागे तु भवत्येव प्रवेशो निरयनिर्णां कीर्तादेषु च सर्वेषु युगेषु भवमुक्तये पूजनीयो महादेवो ब्राह्मणैश्च सुरासुरैः हरः स्मर हरो ब्रह्मन् घोरसंसारतारकः हृतः स्मरो महेशेन स संसारप्रवर्तकः परं तव्यभिचारेण भक्तिः कार्या महेश्वरी शिवपूजां विना नान्य दुहितं मोक्षकारणं धर्मार्थकाममोक्षाणां साधनं शिवपूजनं यः करोति सर्वेषां स्मृतः सम्पूजितः प्रभुः स शङ्करः पूजनीयो नियमेनान्वहं मुदा यः शिवो मङ्गलाजानिः विधते मङ्गलं नृणां स एव शङ्करस्तस्मात् स्यैवाभ्यर्चनं वरं शङ्करं यो अर्चये नित्यं त्रिकालं सर्वसाधनैः शङ्करः सकरत्वेव प्रीतस्तन्नियमात् प्रभुः संसारसागरं तर्तुं तरीर्णामैव शङ्करं नान्यनाम तथा सार घोरसंसारतारकं शाङ्करं नाम विमला मिष्टार्थफलदं विधे तन्नाम मुक्तिदं भव्यं संसारभयनाशकम् शङ्करस्मरणं नित्यं तथा शङ्करपूजनम् इहामुत्रार्थलाभाय कर्तव्यं नित्यकर्मवत् तत्त्यागे तु भवत्येव प्रवेशो निरयनिर्णां कीर्तादेषु च सर्वेषु युगेषु भवमुक्तये पूजनीयो महादेवो ब्राह्मणैश्च सुरासुरैः हरः स्मर हरो ब्रह्मन् घोरसंसारतारकः हृतः स्मरो महेशेन स संसारप्रवर्तकः परं तव्यभिचारेण भक्तिः कार्या महेश्वरी शिवपूजां विना नान्य दुहितं मोक्षकारणं धर्मार्थकाममोक्षाणां साधनं शिवपूजनं यः करोति सर्वेषां स्मृतः सम्पूजितः प्रभुः स शङ्करः पूजनीयो नियमेनान्वहं मुदा यः शिवो मङ्गलाजानिः विधते मङ्गलं नृणां स एव शङ्करस्तस्मात् स्यैवाभ्यर्चनं वरं शङ्करं यो अर्चये नित्यं त्रिकालं सर्वसाधनैः शङ्करः सकरत्वेव प्रीतस्तन्नियमात् प्रभुः संसारसागरं तर्तुं तरीर्णामैव शङ्करं नान्यनाम तथा सार घोरसंसारतारकं शाङ्करं नाम विमला मिष्टार्थफलदं विधे तन्नाम मुक्तिदं भव्यं संसारभयनाशकम् शङ्करस्मरणं नित्यं तथा शङ्करपूजनम् इहामुत्रार्थलाभाय कर्तव्यं नित्यकर्मवत् तत्त्यागे तु भवत्येव प्रवेशो निरयनिर्णां कीर्तादेषु च सर्वेषु युगेषु भवमुक्तये पूजनीयो महादेवो ब्राह्मणैश्च सुरासुरैः हरः स्मर हरो ब्रह्मन् घोरसंसारतारकः हृतः स्मरो महेशेन स संसारप्रवर्तकः परं तव्यभिचारेण भक्तिः कार्या महेश्वरी